ओजश्च चौज ओजश्च मे चौज ओजश्च मे च मे सहः सहो मे च मे सहः सहो मे सहश्च च सहो मे सहश्च सहश्च च सहस्राश्च मे च सहस्राश्च मे च माजुराजुर्मे च माजुः आजुराजुर्मे आजुश्च चाजुर्मे आजुश्च आजुश्च चाजुराजुश्च मे चाजुराजुश्च मे च मे झरा झरा मे च मे झरा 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 मे झरा च झरा मे झरा च झरा च झरा झरा च मे च झरा झरा च मे च आत्मा मे च आत्मा आत्मा मे आत्मा च आत्मा मे आत्मा च आत्मा चात्मात्मा च मे चात्मात्मा च मे च मे तनोस्तनोर्मे च मे तनोस्तनोर्मे तनोश्च च तनोर्मे तनोश्च तनोस्तनोश्च मे च तनोस्तनोश्च मे च मे शर्म शर्म मे च मे शर्म सर्प सर्प मे सर्प च सर्प मे सर्प शर्म च शर्म शर्म च मे च शर्म शर्म च मे च मे वर्प वर्प च मे च मे वर्प वर्म वर्म मे वर्म च वर्म मे वर्म च वर्म च वर्म वर्म च मे च वर्प वर्प च मे च चमेङ्गान्यङ्गानि मे च चमेङ्गानि मेङ्गानि मे मेङ्गानि च मेङ्गान्यङ्गानि मे मेङ्गानि च चाङ्गानि मे मेङ्गानि च अङ्गानि च चाङ्गान्यङ्गानि च मे चाङ्गान्यङ्गानि च मे च मे स्थानि मे च मे स्थानि स्थान्यस्थानि मे स्थानि च चास्थानि मे स्थानि च स्थानि च स्थानि च मे च मे परोगं च परोगं च मे च मे परोगं च परोगं च मे परोगं च परोगं च मे परोगं च परोगं च परोगं च परोगं च मे च परोगं च परोगं च मे च मे शरीराणि शरीराणि मे च मे शरीराणि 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 मे शरीराणि च शरीराणि मे शरीराणि च शरीराणि च शरीराणि शरीराणि च मे च शरीराणि शरीराणि च मे च मे इति मे जयेष्ठं च जयेष्ठं जयेष्ठं च मे च जयेष्ठं जयेष्ठं च मे च माधिपत्यमाधिपत्यं मे च माधिपत्यमाधिपत्यं मे माधिपत्यं च चाधिपत्यं मे माधिपत्यं च आधिपत्यं च चाधिपत्यमाधिपत्यं च मे चाधिपत्यमाधिपत्यं च मे आधिपत्यमित्याधिपत्यं च मे च मे मन्युर्मे च मे मन्युः मे मन्युर्मे मन्यश्च च मन्युर्मे मन्यश्च च मन्युर्मन्यश्च मे च मन्युर्मन्यश्च मे च मे भामो भामो मे च मे भामः मे भामो मे भामश्च च भामो मे भामश्च च भामो भामश्च मे च भामो भामश्च मे च च मे मोहो मे च मे मः मे मोमो मे मश्च चामो मे मश्च अमश्च चामोमश्च मे चामोमश्च मे च मे भो मे च मे मे भो मे भश्च जाम्भो मे भश्च अम्भश्च जाम्भोम्भश्च मे चाम्भोम्भश्च मे च मे झेमा झेमा मे च मे झेमा झेमा मे झेमा च झेमा मे झेमा च झेमा च झेमा च मे च झेमा च मे
च मे महिमा महिमा मे च मे महिमा महिमा मे महिमा च महिमा मे महिमा च महिमा च महिमा च मे च महिमा च मे च मे च मे महिमा मे च मे महिमा मे महिमा मे महिमा च महिमा मे महिमा च महिमा च महिमा च मे च महिमा च मे च मे च मे प्रतिमा मे च मे प्रतिमा मे प्रतिमा च प्रतिमा मे प्रतिमा च प्रतिमा च प्रतिमा च मे च प्रतिमा च मे च मे च मे वष्पा मे च मे वष्पा मे वष्पा मे वष्पा च वष्पा मे वष्पा च वष्पा च वष्पा च मे च वष्पा च मे च मे च मे द्राघुजा मे च मे द्राघुजा मे द्राघुजा मे द्राघुजा च द्राघुजा मे द्राघुजा च द्राघुजा च द्राघुजा च मे च द्राघुजा च मे च मे वृद्धिर्वृद्धिर् मे वृद्धं मे वृद्धं मे वृद्धं च वृद्धं मे वृद्धं च वृद्धं च वृद्धं च मे च वृद्धं च मे च मे च मे वृद्धिर्वृद्धिर् मे च मे वृद्धिः मे वृद्धिर्वृद्धिर् मे वृद्धिश्च वृद्धिर् मे वृद्धिश्च वृद्धिश्च वृद्धिर्वृद्धिश्च मे च वृद्धिर्वृद्धिश्च मे च मे च मे सत्यगुं सत्यं मे च मे सत्यं मे सत्यगुं सत्यं मे सत्यं च सत्यं मे सत्यं च सत्यं च सत्यगुं सत्यं च मे च सत्यगुं सत्यं च मे च मे च मे श्रद्धा मे च मे श्रद्धा श्रद्धा मे श्रद्धा च श्रद्धा मे श्रद्धा च श्रद्धा च श्रद्धा च मे च श्रद्धा च मे श्रद्धेति श्रद्धा च मे च मे जगन् मे च मे जगत् मे जगच्च जगन् मे जगच्च जगन् मे च जगच्च मे च मे च मे धनं मे च मे धनं मे धनं मे धनं च धनं मे धनं च धनं च मे च धनं च मे च मे च मे वशो मे च मे वशः मे वशो मे वशश्च वशो मे वशश्च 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 मे च वशो वशश्च मे च मे च मे त्रिशिस्त्रिशिर् मे च मे त्रिशिः मे त्रिशिस्त्रिशिर् मे त्रिशिश्च त्रिशिर् मे त्रिशिश्च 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 मे त्रिशिस्त्रिशिश्च मे च मे च मे क्रीडा मे च मे क्रीडा क्रीडा मे क्रीडा च क्रीडा मे क्रीडा च क्रीडा च क्रीडा च मे च क्रीडा च मे च मे च मे मोदो मे च मे मोदः मे मोदो मे मोदश्च च मोदो मे मोदश्च मोदश्च च मोदश्च मे च मोदश्च मे च मे च मे जातं मे च मे जातं मे जातं मे जातं च जातं मे जातं च जातं च मे च जातं च मे च मे च मे जनिष्यमानं च मे जनिष्यमानं मे जनिष्यमानं मे जनिष्यमानं च जनिष्यमानं मे जनिष्यमानं च जनिष्यमानं च जनिष्यमानं च मे च जनिष्यमानं च मे च मे च मे सोत्तगुं मे च मे सोत्तं मे सोत्तगुं मे सोत्तं च सोत्तं मे सोत्तं च सोत्तं च सोत्तगुं सोत्तं च मे च सोत्तगुं सोत्तं च मे सोत्तमिति सोत्तम्
च मे सुकृतगुं सुकृतं मे च मे सुकृतं सुकृतं मे सुकृतं च सुकृतं मे सुकृतं च सुकृतगुं सुकृतं च मे च सुकृतगुं सुकृतं च मे सुकृतमिति सुकृतं च मे च मे वित्तं मे च मे वित्तं मे वित्तं मे वित्तं च वित्तं मे वित्तं च वित्तं च वित्तं च मे च वित्तं च मे च मे वेद्यं मे च मे वेद्यं मे वेद्यं मे वेद्यं च वेद्यं मे वेद्यं च वेद्यं च वेद्यं च मे च वेद्यं च मे च मे भूतं मे च मे भूतं मे भूतं मे भूतं च भूतं मे भूतं च भूतं च भूतं च मे च भूतं च मे च मे भविष्यत् मे च मे भविष्यत् मे भविष्यत् मे भविष्यत् च भविष्यन् मे भविष्यत् भविष्यन् च भविष्यत् च मे च भविष्यत् च मे च मे सुगं मे च मे सुगं मे सुगं च सुगं मे सुगं च सुगं च मे च सुगं च मे सुगमिति सुगं च मे सुपथगुं सुपथं मे च मे सुपथं मे सुपथगुं सुपथं मे सुपथं च सुपथं मे सुपथं च सुपथं च सुपथगुं सुपथं च मे च सुपथगुं सुपथं च मे सुपथमिति सुपथं च मे च मरुद्धं मे च मरुद्धं मरुद्धं मे मरुद्धं च मे मरुद्धं च रुद्धं च मे च मे च मे च मरुद्धं मे च मरुद्धे मरुद्धं मे मरुद्धिश्च मे मरुद्धिश्च रद्धिश्च मे रद्धिश्च मे च मे क्लुप्तं मे च मे क्लुप्तं मे क्लुप्तं मे क्लुप्तं च क्लुप्तं मे क्लुप्तं च क्लुप्तं च क्लुप्तं च मे च क्लुप्तं च मे च मे क्लुप्तिं मे च मे क्लुप्तिः मे क्लुप्तिं मे क्लुप्तिश्च क्लुप्तं मे क्लुप्तिश्च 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 मे च क्लुप्तिश्च मे च मे मदर् मे च मे मदिः मे मदर् मे मदिश्च मदर् मे मदिश्च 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 मे च मदिश्च मे च मे सुमतिः मे च मे सुमतिः मे सुमतिः मे सुमतिश्च मे सुमतिश्च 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 मे च सुमतिश्च मे सुमतिरिति सुमतिः च मे च मे इति मे ज्ञात्रं च मे च मे सोऽस्मे च मे मे सोऽस्मे मे सोश्च सोर्मे मे सोश्च सोश्च मे च सोश्च मे च मे प्रसोर्मे च मे प्रसोः प्रसोर्मे मे प्रसोश्च प्रसोर्मे मे प्रसोश्च प्रसोश्च च प्रसोश्च मे च प्रसोश्च मे प्रसोरिति प्रासोः मे च मे सीरगुं सीरं मे च मे सीरं मे सीरगुं सीरं मे सीरं च सीरं मे सीरं च सीरगुं सीरं च मे च सीरगुं सीरं च मे च मे लयो मे च मे लयः लयो मे लयश्च च लयो मे लयश्च लयश्च मे च लयश्च मे च मरुतं मे च मरुतं मे मरुतं च चर्तं मे मरुतं च चर्तं च मे चर्तं
रक्तमृतं च मे मे च मे मृतममृतं मे च मे मृतं मे मृतममृतं मे मृतं च चामृतं मे मृतं च चामृतममृतं च मे चामृतममृतं च मे च मे यक्ष्मम यक्ष्मं मे च मे यक्ष्मं मे यक्ष्मम यक्ष्मं मे यक्ष्मं च यक्ष्मं मे यक्ष्मं च यक्ष्मं च यक्ष्मम यक्ष्मं च मे च यक्ष्मम यक्ष्मं च मे च मे नाम यतनामयन् मे च तमे मे च मे नाम यतनामयन् मे च मे नाम यत मे नाम यतनामयन् मे नाम यच्च च नामयन् मे नाम यच्च नाम यच्च च नाम यतनाम यच्च मे च नाम यतनाम यच्च मे च मे जीपातुर्मे च मे जीपातुः जीवातुर्मे जीवातुश्च जीवातुर्मे जीवातुश्च जीवातुश्च जीवातुर्जेवातुश्च मे च जीवातुर्जेवातुश्च मे च मे दीर्घायुक्तं दीर्घायुक्तं मे च मे दीर्घायुक्तं मे दीर्घायुक्तं दीर्घायुक्तं मे दीर्घायुक्तं च दीर्घायुक्तं मे दीर्घायुक्तं च दीर्घायुक्तं च दीर्घायुक्तं दीर्घायुक्तं च मे च दीर्घायुक्तं दीर्घायुक्तं च मे दीर्घायुत्वमिति दीर्घायुत्वं मे च मे न मित्रमन मित्रं मे च मे न मित्रं मे न मित्रमन मित्रं मे न मित्रं च न मित्रं मे न मित्रं च मित्रं च जान मित्रमन मित्रं च मे च न मित्रमन मित्रं च मे च मे भयमभयं मे च मे भयं मे भयमभयं मे भयं च भयं मे भयं च अभयं च भयमभयं च मे च भयमभयं च मे च मे सुगं सुगं मे च मे सुगं मे सुगं सुगं मे सुगं च सुगं मे सुगं च सुगं च मे च सुगं च मे सुगमिति सुगं च मे च मे शयनगुं शयनं मे च मे शयनं मे शयनगुं शयनं मे शयनं च शयनं मे शयनं च शयनगुं शयनं च मे च शयनगुं शयनं च मे च मे सूषा सूषा मे च मे सूषा सोषा सोषा मे सोषा च सोषा मे सोषा च सूषा च सूषा सूषा च मे च सूषा सूषा च मे सोषेति सोषा मे च मे सुदिनगुं सुदिनं मे च मे सुदिनं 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 मे सुदिनं च सुदिनं मे सुदिनं च सुदिनगुं सुदिनं च मे च सुदिनगुं सुदिनं च मे सुदिनमिति सुदिनं च मे च मे इति मे चोर्गोर्च मे चोर्गोर्च मे च मे सोन्द्रता सोन्द्रता मे च मे सोन्द्रता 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 मे सोन्द्रता च सोन्द्रता मे सोन्द्रता च सोन्द्रता च सोन्द्रता सोन्द्रता च मे च सोन्द्रता सोन्द्रता च मे च मे पयः पयो मे च मे पयः पयः पयो मे पयश्च च पयो मे पयश्च पयश्च च पयः पयश्च मे च पयः पयश्च मे च मे रसो रसो मे च मे रसः मे रसो रसो मे रसश्च च रसो मे रसश्च रसश्च च रसो रसश्च मे च रसो रसश्च मे च मे घृतं घृतं मे च मे घृतं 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 मे घृतं च घृतं मे घृतं च घृतं घृतं च मे च घृतं घृतं च मे च मे मथु मथु मे च मे मथु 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 मे मथु च मथु मे मथु च मथु मथु च मे च मथु मथु च मे च मे सग्धिः सग्धिर्मे च मे सग्धिः सग्धिः सग्धिर्मे सग्धिश्च सग्धिर्मे सग्धिश्च सग्धिश्च सग्धिः सग्धिश्च मे च सग्धिः सग्धिश्च मे च मे सपेतिः सपेतिर्मे च मे सपेतिः सपेतिः सपेतिर्मे
मे सपेतिश्च च सपेतिर्मे मे सपेतिश्च सपेतिश्च च सपेतिः सपेतिश्च मे च सपेतिः सपेतिश्च मे सपेतिरिति सा पेतिः च मे च मे कृषिः कृषिर्मे च मे कृषिः मे कृषिः कृषिर्मे मे कृषिश्च च कृषिर्मे मे कृषिश्च कृषिश्च च कृषिः कृषिश्च मे च कृषिः कृषिश्च मे च मे वृष्टिर्वृष्टिर्मे च मे वृष्टिः मे वृष्टिर्वृष्टिर्मे वृष्टिश्च च वृष्टिर्मे वृष्टिश्च वृष्टिश्च च वृष्टिर्वृष्टिश्च मे च वृष्टिर्वृष्टिश्च मे च मे चैत्रं चैत्रं मे च मे चैत्रं मे चैत्रं चैत्रं मे चैत्रं च चैत्रं मे चैत्रं च चैत्रं च चैत्रं चैत्रं च मे च चैत्रं चैत्रं च मे च औद्भिद्यमौद्भिद्यं मे च औद्भिद्यं औद्भिद्यमौद्भिद्यं मे औद्भिद्यं च चाद्भिद्यं मे औद्भिद्यं च औद्भिद्यं च चौद्भिद्यमौद्भिद्यं च मे चौद्भिद्यमौद्भिद्यं च मे औद्भिद्यमित्योतभिद्यं च मे च मे रगि रगिर्मे च मे रगिः मे रजि रजिर्मे रजिश्च च रजिर्मे रजिश्च रगिश्च च रगि रगिश्च मे च रगि रगिश्च मे च मे राजो राजो मे च मे राजः मे राजो राजो मे राजश्च च राजो मे राजश्च राजश्च च राजो राजश्च मे च राजो राजश्च मे च मे पुष्टं पुष्टं मे च मे पुष्टं मे पुष्टं पुष्टं मे पुष्टं च पुष्टं मे पुष्टं च पुष्टं च पुष्टं पुष्टं च मे च पुष्टं पुष्टं च मे च मे पुष्टिः पुष्टिर्मे च मे पुष्टिः मे पुष्टिः पुष्टिर्मे पुष्टिश्च च पुष्टिर्मे पुष्टिश्च पुष्टिश्च च पुष्टिः पुष्टिश्च मे च पुष्टिः पुष्टिश्च मे च मे विभो विभो मे च मे विभो मे विभु विभु मे विभु च विभु मे विभु च विभो च विभो विभो च मे च विभो विभो च मे विभृति विभो च मे च मे प्रभु प्रभु मे च मे प्रभु मे प्रभु प्रभु मे प्रभु च प्रभु मे प्रभु च प्रभु च प्रभु प्रभु च मे च प्रभु प्रभु च मे प्रभृति प्रभो मे च मे बहु बहु मे च मे बहु मे बहु बहु मे बहु च बहु मे बहु च बहु च बहु बहु च मे च बहु बहु च मे च मे भोजो भोजो मे च मे भोजः मे भोजो भोजो मे भोजश्च च भोजो मे भोजश्च भोजश्च च भोजो भोजश्च मे च भोजो भोजश्च मे च मे पूर्णं पूर्णं मे च मे पूर्णं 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 मे पूर्णं च पूर्णं मे पूर्णं च पूर्णं च पूर्णं पूर्णं च मे च पूर्णं पूर्णं च मे च मे पूर्णतरं पूर्णतरं मे च मे पूर्णतरं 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 मे पूर्णतरं च पूर्णतरं मे पूर्णतरं च पूर्णतरं च पूर्णतरं पूर्णतरं च मे च पूर्णतरं पूर्णतरं च मे पूर्णतरमिति पूर्णतरं च मे च मे क्षितिरक्षितिर्मे च मे क्षितिः क्षितिरक्षितिर्मे क्षितिश्च चाक्षितिर्मे क्षितिश्च क्षितिश्च चाक्षितिरक्षितिश्च मे चाक्षितिरक्षितिश्च मे च मे कूजबाः कूजबा मे च मे कूजबाः कूजबा मे कूजबाश्च च कूजबा मे कूजबाश्च कूजबाश्च च कूजबाः कूजबाश्च मे च कूजबाः कूजबाश्च मे च मेन्नमन्नं मे च मेन्नं मेन्नमन्नं मेन्नं च चान्नं मेन्नं च अन्नं च चान्नमन्नं च मे चान्नमन्नं च मे च मे क्षुदक्षुन्मे च मे क्षुत् क्षुदक्षुन्मे क्षुच्च चाक्षुन्मे क्षुच्च अक्षुच्च चाक्षुदक्षुच्च मे चाक्षुदक्षुच्च मे च मे बृहजो बृहजो मे च मे बृहजः बृहजो बृहजो मे
ब्रेहयश्च च ब्रेहयो मे ब्रेहयश्च ब्रेहयश्च च ब्रेहयो ब्रेहयश्च मे च ब्रेहयो ब्रेहयश्च मे च मे जबा जबा मे च मे जबा जबा मे जबा अष्ट जबा मे जबा अष्ट अष्ट च जबा जबा अष्ट मे च जबा जबा अष्ट मे च मे माषा माषा मे च मे माषा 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 मे माषा अष्ट च माषा मे माषा अष्ट माषा अष्ट च माषा माषा अष्ट मे च माषा माषा अष्ट मे च मे तिला मे च मे तिला तिला मे तिला अष्ट तिला मे तिला अष्ट तिला अष्ट च तिला अष्ट मे च तिला अष्ट मे च मे मुद्गा मुद्गा मे च मे मुद्गा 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 मे मुद्गा च मुद्गा मे मुद्गाश्च मुद्गाश्च च मुद्गा मुद्गाश्च मे च मुद्गा मुद्गाश्च मे च मे खल्बा खल्बा मे च मे खल्बा खल्वा खल्वा मे खल्वा अष्ट च खल्वा मे खल्वा अष्ट खल्बा अष्ट च खल्बा खल्बा अष्ट मे च खल्बा खल्बा अष्ट मे च मे गोधूमा गोधूमा मे च मे गोधूमा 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 मे गोधूमा अष्ट च गोधूमा मे गोधूमा अष्ट गोधूमा अष्ट च गोधूमा गोधूमा अष्ट मे च गोधूमा गोधूमा अष्ट मे च मे मसूरा मसूरा मे च मे मसूरा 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 मे मसूरा अष्ट च मसूरा मे मसूरा अष्ट मसूरा अष्ट च मसूरा मसूरा अष्ट मे च मसूरा मसूरा अष्ट मे च मे प्रियंगवः प्रियंगवो मे च मे प्रियंगवः प्रियंगवो मे प्रियंगवश्च च प्रियंगवो मे प्रियंगवश्च प्रियंगवश्च च प्रियंगवः प्रियंगवश्च मे च प्रियंगवः प्रियंगवश्च मे च मे नवो नवो मे च मे नवः नवो नवो मे नवश्च च नवो मे नवश्च नवश्च च नवो नवश्च मे च नवो नवश्च मे च मे श्यामाका श्यामाका मे च मे श्यामाका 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 मे श्यामाका अष्ट च श्यामाका मे श्यामाका अष्ट श्यामाका अष्ट च श्यामाका श्यामाका अष्ट मे च श्यामाका श्यामाका अष्ट मे च मे निबारा निबारा मे च मे निबारा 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 मे निबारा अष्ट च निबारा मे निबारा अष्ट निबारा अष्ट च निबारा निबारा अष्ट मे च निबारा निबारा अष्ट मे च मे इति मे ओ यच्छन्महिषस्तुवः यत्त्वा
क्रुद्धः परोपपवन्यनागदवत्या सुकल्पमग्रेतस्तव पुनस्त्वद्दीपयामसि यस्ते मन्युपरोक्तस्य पृथिवीमनुदध्वसे आदित्या विश्वे तद्देवा वसवश्च समाभरन् मनोज्योतर्जुषतामाद्यं विच्छिन्नैजज्जगं सविमं दधातु बृहस्पतिस्तनुता विमन्दो विश्वे देवा इहमादयन्ताम् सप्तते अग्ने सवितः सप्तजिह्वा सप्तऋषयः सप्तधामः प्रजाणि सप्तहोत्राः सप्तधात्वा यजन्ति सप्तयोनिरापणस्वाधतेन पुनरोर्जानिवर्तस्व पुनरग्न इषाजुषान् पुनर्नः पाहि विश्वतः सहरय्यानिवर्तस्वाग्ने पिण्डस्वधारया विश्वप्श्रिया विश्वतस्परे लेकस्तलेकस्तुलेकस्तेन आदित्या आज्यञ्जुषा नाभियन्तु केतस्तेन आदित्या आज्यञ्जुषा नाभियन्तु विवस्वागुम्मदितर्देव ज्योतिस्तेन आदित्या आज्यञ्जुषा नाभियन्तु धातुस्वरप्रोक्तो वेदान्तेज प्रतिष्ठितः तस्य प्रगतिलीनस्य यः परः स महेश्वरः पुष्पाञ्जलिं समर्पयामि ॐ यत्ते रुद्रपुरोक्षनुस्तत्त्वातो अनुवातु ते तस्मै ते रुद्रसंवत्सरेण नमस्करोमि ॐ यत्ते रुद्रदक्षिणाधनस्तद्वातो अनुवातु ते तस्मै ते रुद्रपरिवत्सरेण नमस्करोमि ॐ यत्ते रुद्रपश्चाद्धनस्तद्वातो अनुवातु ते तस्मै ते रुद्रेदावत्सरेण नमस्करोमि ॐ यत्ते रुद्रोत्तराद्धनस्तद्वातो अनुवातु ते तस्मै ते रुद्रेदावत्सरेण नमस्करोमि ॐ यत्ते रुद्रोपरिधनस्तद्वातो अनुवातु ते तस्मै ते